रागभद्रा द्रहयतु दयिता पूर्वभीमाग्नयाते याभ्यां शुश्रूषुरासीः कुरुकुलजनने क्षत्रविप्रोदिताभ्यां ब्रह्मभ्यां ब्रह्मिताभ्यां चितिसुखवपुषा कृष्णनामास्पदाभ्यां निर्भेदाभ्यां विशेषाद् द्व्यचनविषयाभ्याम् उभाभ्याम् अमूभ्यां तुभ्यं च क्षेमदेभ्यः सरसिजविलसल्लोचनेभ्यो नमोऽस्तु। गच्छन् सौगन्धिकार्थं पतिसह हनुमतः पुच्चमच्चस्य भीमः प्रोद्धर्तुं नाशकत्सत्त्वमुरुवपुषा भीषयामास चेति पूर्णज्ञानोजसोस्ते गुरुतमवपुषोः श्रीमदानन्दतीर्थक्रीडामात्रं तदेतत् प्रमददसुधियां मोहकद्वेषभाजाम् बह्वीः कोटिरटीकः कुटिलकटुमतीन् उत्कटाटोपकोपान् द्राक्षत्वं सत्वरत्वाच्चरणदगदया पोथयामासिथारीन् उन्मथ्या तथ्यमिथ्या त्वचनवचनान् उत्फतस्थांस्तथान्यान् प्रायच्चः स्वप्रियायै प्रियतमकुसुमं प्राणतस्मै नमस्ते। देहादुत्क्रामितानाम् अधिपतिरसताम् अक्रमात्वग्रबुद्धिः क्रुद्धः क्रोधैकवश्यः कृमिरिवमणिमान् दुष्कृति निष्क्रियार्थं चक्रे भूचक्रमेत्य क्रकचमिव सतां चेतसत्कष्टशास्त्रं दुस्तर्कं चक्रपाणे गुणगणविरहं जीवितां चाधिकृत्य तद्दुष्प्रेक्षानुसारात् कतिपयपुनरैः आदृतो नैर्विसृष्टो ब्रह्माहं निर्गुणोऽहं विधतमिदमिति केशपाषण्डवादः तद्युक्त्या भासजालप्रसरविशरोद्दाहदक्षप्रमाण ज्वालामालाधराग्निः पवनविजयते देवतारस्तृतीयः आक्रोशन्तो निराशा भयभरविवशस्वाशयाच्चिन्नदर्प पाशन्तो देशनाशस्त्विति बतकुधियां नाशमाशाधजाशु धावन्तो श्लीलशीला विथथ शपथ शापाशिवाः शान्तशौर्याः त्वद्वाक्या सिंहनादे सपति दादृशिरे मायुगो मायवस्ते त्रिष्वप्येवावतारेश्वरिभिरपघ्रणं हिंसितो निर्विकारः सर्वज्ञः सर्वशक्तिः सकलगुणगणापूर्णरूपप्रगल्भः स्वच्छन्दमृत्युः सुखैषि सुजनं देवकीं चित्रमत्रा त्राता यस्य कामा